CIET NCERT द्वारा प्रस्तुतमस्ति सप्तम कक्षायाः संस्कृतध्वनिपाठ्यपुस्तकं दीपकम्। द्वितीयः पाठः पृष्ठसङ्ख्या 15। नित्यं पिबामः सुभाषितरसम्। अत्र एकं चित्रमस्ति। चित्रे एकः अध्यापकः कक्षायामस्ति। कक्षायां बहवः छात्राः उपविष्टाः सन्ति। एकः दृष्टिहीनः बालकः अग्रे पङ्क्तौ तिष्ठति। बालकाः कांश्चन प्रश्नान् पृच्छन्ति। महोदय, अस्माकं विद्यालयस्य भित्तौ अयोग्यः पुरुषो नास्ति, योजकस्तत्र दुर्लभः इति लिखितमस्ति। अस्य कः भावः इति कृपया बोधयतु। शिक्षकः वदति, भो सुशीले, अस्य भावार्थः अस्ति यत् अस्मिन् जगति कोऽपि अयोग्यः नास्ति, सर्वे योग्याः सन्ति, परन्तु प्रेरकस्य मार्गदर्शकस्य च अभावः अस्ति। एका बालिका वदति, मान्यवर, अहम् अपि विद्यालयस्य परिसरे एतादृशं श्लोकं पठितवती। अपरस्मिन् चित्रे शिक्षकः छात्रैः सह वार्तालापं करोति। सः वदति, रमे, एतानि सुभाषितानि सन्ति। अस्माकं चिन्तनविकासाय एव एतानि सुभाषितानि विद्यालयस्य परिसरे स्थापितानि। एकः छात्रः पृच्छति, महोदय, सुभाषितानि इत्यनेन कः अभिप्रायः? शिक्षकः उत्तरति, वत्स, मानवानां विविधमूल्यानां विकासाय श्रेष्ठजनैः उक्तानि सुवचनानि एव सुभाषितानि। पृष्ठसङ्ख्या 16। श्रीमन्, सुभाषितानां पठनेन कः लाभः? अत्र चित्रे शिक्षकः छात्रैः सह वार्तालापं करोति। शिक्षकः उत्तरति, प्रिय सुरेश, सुभाषितानां पठनेन अस्माकं नैतिकः, सामाजिकः च विकासः भवति। अस्माभिः किं कर्तव्यं, किञ्च न कर्तव्यम् इति सुभाषितानि बोधयन्ति। अपरस्मिन् चित्रे शिक्षकः हस्तमुत्थाय छात्रान् किञ्चित् वदति। छात्रा पृच्छति, अहो, वयमपि सुभाषितानि पठितुम् इच्छामः, कृपया अस्मान् पाठयतु। शिक्षकः वदति, समीचीनं, तर्हि वयं सुभाषितानां रसं पिबामः। वस्त्रेण वपुषा वाचा विद्यया विनयेन च वकारैः पञ्चभिर्युक्तो नरो भवति पूजितः। पदच्छेदः वस्त्रेण वपुषा वाचा विद्यया विनयेन च वकारैः पञ्चभिः युक्तः नरः भवति पूजितः। अत्र वस्त्रेण वपुषा वाचा विद्यया विनयेन एतानि पदानि व इति वर्णेन आरम्भितानि सन्ति। अन्वयः वस्त्रेण वपुषा वाचा विद्यया विनयेन च इति एतैः पञ्चभिः वकारैः युक्तः नरः पूजितः भवति। भावार्थः यः जनः समुचितानि वस्त्राणि धारयति, शरीरेण स्वस्थः अस्ति, सदा सुमधुरं हितकरं च वचनं वदति, सर्वदा अध्ययने संलग्नः भवति, तथा च विनम्रतया च व्यवहरति, तादृशः पञ्चभिः वकारैः वस्त्रं, वपुः, वाक्, विद्या, विनयः इत्येतैः युक्तः मनुष्यः लोके सम्मानं प्राप्नोति। पृष्ठसङ्ख्या 17। अत्र एकं चित्रमस्ति। चित्रे एकः बालकः पुस्तकानि अग्रे स्थापयित्वा शयनं करोति। माता तं पुत्रं शब्दैः च ताडयति। षड्दोषा पुरुषेणेह हातव्या भूतिमिच्छता, भयं क्रोध आलस्यं दीर्घसूत्रता। पदच्छेदः षड्दोषाः पुरुषेण इह हातव्याः।
भूतिम् इच्छता निद्रा तन्द्रा भयं क्रोधः आलस्यं दीर्घसूत्रता। अन्वयः इह भूतिम् इच्छता पुरुषेण निद्रा तन्द्रा भयं क्रोधः आलस्यं दीर्घसूत्रता च इत्येते षड्दोषाः हातव्याः। भावार्थः अस्मासु निद्रादयः षड्दोषाः भवन्ति। एते अस्माकम् ऐश्वर्यस्य उन्नतेश्च अवरोधकाः भवन्ति। अतः यदि मानवः स्वजीवने धनिकः विद्वान् वा भवितुम् इच्छति, ऐश्वर्यं वैभवं च प्राप्तुं वाञ्छति, तर्हि सः अतिनिद्रां तन्द्रां भीतिं क्रोधम् आलस्यं विलम्बेन कार्यकरणस्य प्रवृत्तिं च एतान् षड्दोषान् परित्यजेत्। अत्र एकं चित्रमस्ति। चित्रे एकः बालकः प्रसन्नमुद्रायामस्ति। जलपूर्णम् एकं पात्रम् अग्रे स्थापितमस्ति। बालकः जलेन स्नानं करोति। अपरत्र च चित्रे एका बालिका आसन्दिकायाम् उपविष्टा अस्ति। रात्रेः समयः अस्ति। मेषिकादीपः प्रकाशं करोति। बालिका मेषिकादीपस्य प्रकाशे अध्ययनं करोति। अद्भिर्गात्राणि शुध्यन्ति मनः सत्येन शुध्यति विद्या तपोभ्यां भूतात्मा बुद्धिर्ज्ञानेन शुध्यति। पदच्छेदः अद्भिः गात्राणि शुध्यन्ति मनः सत्येन शुध्यति विद्या तपोभ्यां भूतात्मा बुद्धिः ज्ञानेन शुध्यति। अन्वयः गात्राणि अद्भिः शुध्यन्ति मनः सत्येन शुध्यति भूतात्मा विद्या तपोभ्यां शुध्यति बुद्धिः ज्ञानेन शुध्यति। भावार्थः प्रतिदिनं स्नानेन मानवस्य शरीरं स्वच्छं भवति। सत्येन मनः पवित्रं भवति। सत्यकथनेन मनसि द्वन्द्वः भीतिः च न भवति। नित्यं विद्याभ्यासेन परिश्रमेण च जीवस्य शुद्धिः भवति। ज्ञानेन च बुद्धिः निर्मला भवति। अतः मनुष्यः नित्यं स्नानं सत्यकथनं विद्याभ्यासं परिश्रमं ज्ञानार्जनं च कुर्यात्। पृष्ठसङ्ख्या 18। उत्तरं यत् समुद्रस्य हिमाद्रेश्चैव दक्षिणं वर्षं तत् भारतं नाम भारती यत्र सन्ततिः। पदच्छेदः उत्तरं यत् समुद्रस्य हिमाद्रेः च एव दक्षिणं वर्षं तत् भारतं नाम भारती यत्र सन्ततिः। अन्वयः यत् समुद्रस्य उत्तरं हिमाद्रेः च दक्षिणं तद् एव भारतं नाम वर्षं यत्र भारती सन्ततिः अस्ति। भावार्थः अस्मिन् सुभाषिते सुभाषितकारः भारतस्य भौगोलिकं स्वरूपं वर्णयति। हिन्दमहासागरस्य उत्तरभागे हिमालयस्य च दक्षिणभागे यः भूभागः अस्ति तस्य भूभागस्य नाम भारतवर्षम्। अत्रत्याः नागरिकाः भारतीयाः इति प्रसिद्धाः। अत्र एकं चित्रमस्ति। चित्रे एका महिला अस्ति। सा कृष्णवर्णं लम्बवस्त्रं कोट् इति धारयति। तस्याः हस्ते कश्चन प्रमाणपत्रमस्ति। सा मुखेन प्रसन्ना अस्ति। वामतः अपि एकं चित्रमस्ति। तत्र चित्रे एकं घटमस्ति। तत् घटं जलपूर्णमस्ति। जलबिन्दुनिपातेन क्रमशः पूर्यते घटः। सः हेतु सर्वविद्यानां धर्मस्य च धनस्य च। पदच्छेदः जलबिन्दुनिपातेन क्रमशः पूर्यते घटः। सः हेतुः सर्वविद्यानां धर्मस्य च धनस्य च। अन्वयः घटः क्रमशः जलबिन्दुनिपातेन पूर्यते। सः हेतुः सर्वविद्यानां धर्मस्य च धनस्य च भवति। भावार्थः यथा निरन्तरं जलस्य बिन्दूनां पतनेन रिक्तः अपि घटः पूर्णः भवति, तथैव जीवने निरन्तरम् अभ्यासेन सामान्यः अपि मानवः सर्वप्रकारकं ज्ञानं धर्म धनं च लभते। पृष्ठसङ्ख्या 29।
यः पठति लिखति पश्यति परिपृच्छति पंडितान् उपाश्रयति तस्य दिवाकरकिरणैः नलिनीदलमिव विस्तारिता बुद्धिः। पदच्छेदः। यः पठति लिखति पश्यति परिपृच्छति पंडितान् उपाश्रयति तस्य दिवाकरकिरणैः नलिनीदलमिव विस्तारिता बुद्धिः। अन्वयः। यः पठति लिखति पश्यति परिपृच्छति पंडितान् उपाश्रयति च तस्य बुद्धिः दिवाकरकिरणैः नलिनीदलम् इव विस्तारिता भवति। भावार्थः। अस्माभिः आत्मविकासाय सर्वथा श्रेष्ठजनैः सह संगतिः वासश्च कर्तव्यः। यतोहि यः निरन्तरं पठति अर्थात् स्वाध्यायं करोति लिखति पश्यति विविधान् प्रश्नान् करोति स्वस्य संशयं दूरीकरोति ज्ञानिजनानाम् आश्रये अर्थात् समीपे तिष्ठति तस्य बुद्धिः तथैव वर्धते यथा सूर्यस्य किरणैः कमलं पूर्णतया विकसितं भवति। अत्रेकं चित्रमस्ति। चित्रे द्वौ शिक्षकौ स्तः। विज्ञानस्य प्रयोगशालायाम् एका बालिका परीक्षणं करोति। एकः शिक्षकः तां निरीक्षते अपरश्च तां निर्दिशति। प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति जन्तवः तस्मात् तदेव वक्तव्यं वचने का दरिद्रता। पदच्छेदः। प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति जन्तवः तस्मात् तद् एव वक्तव्यं वचने का दरिद्रता। अन्वयः। सर्वे जन्तवः प्रियवाक्यप्रदानेन तुष्यन्ति तस्मात् तदेव वक्तव्यं वचने का दरिद्रता। पृष्ठसंख्या 20। भावार्थः। मधुरभाषणेन सर्वे अपि प्राणिनः अस्माकं सर्वाणि मित्राणि माता पिता भ्राता इत्यादयः प्रसन्नाः भवन्ति। मधुरभाषणेन कापि हानिः नास्ति। अतः सर्वदा मधुरभाषणम् एव करणीयम्। मधुरभाषणे कदापि संकोचः न करणीयः। अत्रेकं चित्रमस्ति। चित्रे वनस्य दृश्यमस्ति। एकः जनः मयूरस्य समक्षं खाद्यवस्तूनि निक्षिपति मयूरः च चञ्च्वा तं खादति। अपरत्र एकः लघुबालकः मृगशावकं तृणान् भोजयति। अपरस्मिन् चित्रे एकः बालकः पर्यङ्के शयनं करोति। सः निद्रामग्नः अस्ति। आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः नास्त्युद्यं समो बन्धुः कृत्वा यं नावसीदति। पदच्छेदः। आलस्यं हि मनुष्याणां शरीरस्थः महान् रिपुः न अस्ति उद्यम समः बन्धुः कृत्वा यं न अवसीदति। अन्वयः। आलस्यं हि मनुष्याणां शरीरस्थः महान् रिपुः अस्ति उद्यम समः बन्धुः नास्ति। जनः यम् उद्यमं कृत्वा न अवसीदति। पृष्ठसंख्या 21। अत्रेकं चित्रमस्ति। चित्रे एकः बालकः दयनीय अवस्थायाम् अस्ति। सः अश्रुबिन्दून् भूमौ पातयति। तस्य वस्त्राणि च भिन्नानि छिन्नानि च सन्ति। अपरत्र एकः बालकः अध्ययने संलग्नः अस्ति। सः प्रसन्नः अस्ति। अपरत्र एकः बालकः प्रयोगशालायां विज्ञानस्य परीक्षणं करोति। भावार्थः। आलस्यम् एव मनुष्यस्य शरीरे विद्यमानः महान् शत्रुः अस्ति। तदेव अस्माकं कार्यस्य सम्पादने अवरोधकं भवति। परिश्रमः एव अस्माकं वास्तविकं मित्रमस्ति। यः परिश्रमं करोति स कदापि दुःखं न प्राप्नोति। अपरत्र एकं चित्रमस्ति। अत्र चित्रे महात्मा व्यासः मयूरपक्षसहाय्येन कर्गदे किञ्चित् लिखति। अग्रे कानिचन पुस्तकानि सन्ति। सः आसन्दे उपविष्टः अस्ति। पार्श्वभागे
एकः मयूरः विचरति। 18 पुराणेषु व्यासस्य वचनद्वयं परोपकारः पुण्याय पापाय परपीडनम्। पदच्छेदः 18 पुराणेषु व्यासस्य वचनद्वयं परोपकारः पुण्याय पापाय परपीडनम्। अन्वयः 18 पुराणेषु व्यासस्य वचनद्वयम् अस्ति। परोपकारः पुण्याय परपीडनं पापाय च भवति। भावार्थः महर्षेः वेदव्यासस्य 18 पुराणानां सारः वचनद्वये अस्ति। एकं परेषाम् उपकारेण पुण्यं भवति, द्वितीयं परेषां पीडनेन पापं भवति इति। अतः अस्माभिः सर्वदा परोपकारः करणीयः, अन्येषां पीडनं कदापि न करणीयम्। पृष्ठसङ्ख्या 22। वयं शब्दार्थान् जानीमः। शब्दः अर्थः हिंदी इंग्लिश मातृभाषया अर्थं लिखन्तु। उत्थाय उत्थानं कृत्वा, खड़े होकर, हैविंग गॉट अप। प्रेरकः प्रेरणादायकः, प्रेरित करने वाला, वन हु इंस्पायर्स। नैतिकः सदाचार युक्तः, नैतिक मोराल अथवा एथिकल। वपुषा शरीरेण शरीर से, बाय फिजिक। सम्मानम आदरः आदर रिस्पेक्ट। हातव्याः त्यक्तव्याः छोड़ना चाहिए, वर्थ डिस्कार्डिंग। भूतिम वैभवम ऐश्वर्य प्रॉस्पेरिटी। तंद्रा अकर्मण्यता कर्महीनता लेसिट्यूड। दीर्घसूत्रता विलंब कार्य प्रवृत्ति, कार्य को आगे टालने की प्रवृत्ति। प्रोक्रास्टिनेशन। अवरोधकाः निवारकाः रोकने वाले, बैरियर्स। वांछति इच्छति चाहता है चाहती है, वॉन्ट्स अथवा डिजायर्स। अद्भिः जलैः जल से, बाय वाटर। भूतात्मा जीवः प्राणी सोल। द्वन्द्वः द्वैधी भावः दुविधा डिलेमा। वर्षम भूमेः विभागः महाद्वीप का विभाग, अ डिवीजन ऑफ कॉन्टिनेंट। संततिः अपत्यम संतान। प्रग्नि निपातेन पतनेन गिरने से, बाय फॉलिंग। पृष्ठ संख्या 23। हेतुः कारणं कारण, रीजन। परिपृच्छति सादरं पृच्छति, विनय से पूछता है पूछती है। हम्बली इंक्वायर्स। उपाश्रयति समीपम गच्छति, पास जाता है जाती है। अप्रोचेस। संगतिः संसर्गः संग एसोसिएशन। तुष्यन्ति संतोषम अनुभवन्ति, संतुष्ट होते हैं। फीलिंग सेटिस्फाइड। रिपुः शत्रुः वैरी एनिमी। पुण्यम सत्कर्मणां फलम, सत्कार्यों के फल। फ्रूट्स ऑफ मेरिटोरियस डीड्स। परपीडनम अन्येभ्यः कष्टप्रदानम, दूसरों को पीड़ा देना। बॉदरिंग अदर्स। अत्र मातृभाषया अर्थं लिखन्तु। रिक्तस्थानानि सन्ति। अत्र रिक्तस्थानेषु स्वस्वमातृभाषया शब्दानाम् अर्थं लिखन्तु। वयम् अभ्यासं कुर्मः। प्रश्न संख्या 1। अधोलिखितानां प्रश्नानाम् उत्तराणि एकपदेन लिखन्तु। क नरः कतिभिः वकारैः पूजितः भवति? रिक्तस्थानं। ख पुरुषेण कति दोषाः हातव्याः? रिक्तस्थानं। ग बुद्धिः केन शुध्यति? रिक्तस्थानं। घ जलबिंदु निपातेन क्रमशः कः पूर्यते? रिक्तस्थानं। ङ आलस्यं केषां महान् रिपुः अस्ति? रिक्तस्थानं। रिक्तस्थानेषु आत्मना उत्तराणि लिखन्तु। पृष्ठ संख्या 24। प्रश्न संख्या 2।
निम्नलिखितानां प्रश्नानाम् उत्तराणि पूर्णवाक्येन लिखन्तु। क. नरः कथं पूजितो भवति? अधोभागे रिक्तस्थानं। ख. पुरुषेण के दोषाः हातव्याः? अधोभागे रिक्तस्थानं। ग. कस्य बुद्धिः विस्तारिता भवति? अधोभागे रिक्तस्थानं। घ. किं कृत्वा मनुष्यः नावसीदति? अधोभागे रिक्तस्थानं। ङ. व्यासस्य वचनद्वयं किम्? अधोभागे रिक्तस्थानम्। प्रश्नसङ्ख्या 3. उदाहरणानुसारं श्लोकांशान् यथोचितं योजयन्तु। अत्र तालिकाद्वयं वर्तते। प्रथमतालिकायां प्रश्नाः सन्ति, द्वितीयतालिकायाम् उत्तराणि सन्ति। परस्परं मेलनं कुर्वन्तु। यथा विद्यया वपुषा वाचा वस्त्रेण विनयेन च। अत्र उदाहरणं प्रदत्तमस्ति। अस्या पङ्क्तेः मेलनं वकारैः पञ्चभिर्युक्तो नरो भवति पूजितः इत्यनया पङ्क्त्या सह कृतमस्ति। अन्यानि आत्मना मेलनं कुर्वन्तु। ख. षड्दोषाः पुरुषेणेः हातव्याः भूतिमिच्छता। ग. अद्भिर्गात्राणि शुध्यन्ति मनः सत्येन शुध्यति। घ. उत्तरं यत् समुद्रस्य हिमाद्रेश्चैव दक्षिणं। ङ. जलबिन्दुनिपातेन क्रमशः पूर्यते घटः। द्वितीयतालिकायाम् अन्याः पङ्क्तयः सन्ति। निद्रा तन्द्रा भयं क्रोध आलस्यं दीर्घसूत्रता। वकारैः पञ्चभिर्युक्तो नरो भवति पूजितः। वर्षं तत् भारतं नाम भारती यत्र सन्ततिः। सः हेतु सर्वविद्यानां धर्मस्य च धनस्य च। विद्या तपोभ्यां भूतात्मा बुद्धिर्ज्ञानेन शुध्यति। अत्र उचित उत्तरप्रदानं मेलनेन कुर्वन्तु। पृष्ठसङ्ख्या 25। प्रश्नसङ्ख्या 4. निम्नलिखितानां वाक्यानां समानार्थकान् श्लोकांशान् पाठात् चित्वा लिखन्तु। क. मधुरवाण्या सर्वे प्रसन्नाः भवन्ति। अग्रे रिक्तस्थानं। ख. परिश्रमेण तुल्यः बान्धवः नास्ति। अग्रे रिक्तस्थानं। ग. परोपकारेण मानवस्य पुण्यार्जनं भवति। रिक्तस्थानं। घ. हिन्दमहासागरात् हिमालयपर्यन्तं भारतवर्षम्। अग्रे रिक्तस्थानं। रिक्तस्थानेषु उत्तराणि लिखन्तु। प्रश्नसङ्ख्या 5. अधोलिखितानां शब्दानाम् उदाहरणानुसारं पर्यायपदानि लिखन्तु। अत्र एकं चित्रमस्ति। चित्रे एकः जनः तिष्ठति। तस्य अग्रे आसन्दिकायाम् एकं पुस्तकमस्ति। स पुस्तकं पश्यति। यथा वपुः। अग्रे लिखितमस्ति रिक्तस्थाने शरीरम्। अर्थात् वपुः इत्यस्य पर्यायपदमस्ति शरीरम्। अन्यानि आत्मना लिखन्तु। क. जलम्। अग्रे रिक्तस्थानं। ख. लोचनं। रिक्तस्थानं। ग. धनं। रिक्तस्थानं। घ. बुद्धिः। रिक्तस्थानं। ङ. रिपुः। रिक्तस्थानं। रिक्तस्थानेषु उत्तराणि लिखन्तु। अत्र इदम् अवधेयम्। तृतीयाविभक्तेः शब्दरूपाणि उच्चैः पठन्तु स्मरन्तु च। शब्दः एकवचनं, द्विवचनं, बहुवचनं। रिपीट। पुल्लिङ्ग् शब्दाः छात्र, छात्रेण, छात्राभ्यां, छात्रैः। शिक्षक, शिक्षकेण, शिक्षकाभ्यां, शिक्षकैः। स्त्रीलिङ्ग् शब्दाः विद्या, विद्यया, विद्याभ्यां, विद्याभिः। छात्रा, छात्रया, छात्राभ्यां, छात्राभिः। नपुंसकलिङ्ग् शब्दाः ज्ञान, ज्ञानेन, ज्ञानाभ्यां, ज्ञानैः। किं, केन, काभ्यां, कहे। पृष्ठसङ्ख्या 26। प्रश्नसङ्ख्या 6। अधः रिक्तस्थानानि तृतीयाविभक्तेः समुचितरूपैः पूरयन्तु। एकवचनं, द्विवचनं, बहुवचनं। सुधाखण्डेन, सुधाखण्डाभ्यां, सुधाखण्डैः। एवं प्रकारेण वृक्षेण रिक्तस्थानं,
रिक्तस्थानं रिक्तस्थानं लताभ्यां लताभिः रिक्तस्थानं देशाभ्यां देशैः पुण्येन रिक्तस्थानं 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 विनयैः अत्र रिक्तस्थानेषु समुचितं पदं तत्समक्षं पदं दृष्ट्वा लिखन्तु। प्रश्नसङ्ख्या 7 कोष्ठके पदानि विलिख्य सुभाषितं पूरयन्तु। प्रश्नसङ्ख्या 7 कोष्ठके पदानि विलिख्य सुभाषितं पूरयन्तु। सुभाषितस्य कानिचन पदानि विलिखितानि सन्ति, कानिचन पदानि न सन्ति, तेषां स्थाने रिक्तस्थानानि सन्ति। रिक्तस्थानेषु उचितं पदं लिखन्तु। उत्तरं यत् रिक्तस्थानं, हिमाद्रेश्चैव रिक्तस्थानं, रिक्तस्थानं तत् भारतं रिक्तस्थानं, भारती यत्र रिक्तस्थानं, रिक्तस्थानं सर्वे तुष्यन्ति रिक्तस्थानं, तस्मात् रिक्तस्थानं वक्तव्यं वचने का रिक्तस्थानं। प्रश्नसङ्ख्या 8 उपर्युक्तानि सुभाषितानि पठित्वा रिक्तस्थानानि पूरयन्तु। क आलस्यं हि मनुष्याणां शरीरस्थो रिक्तस्थानं रिपुः। ख रिक्तस्थानं वचने का दरिद्रता। ग यः पठति लिखति पृच्छति रिक्तस्थानं। घ स हेतुः सर्वविद्यानां रिक्तस्थानं धनस्य च। ङ रिक्तस्थानं बुद्धिर्ज्ञानेन शुध्यति। रिक्तस्थानेषु उत्तराणि लिखन्तु। पृष्ठसङ्ख्या 27 योग्यताविस्तरः। अग्रे एकं स्फोरकपटलमस्ति, तस्य वामतः दक्षिणतः च बालकाः सन्ति। बालकौ हस्ते पुस्तकानि आदाय स्तः। एका बालिका नमति, अपरा च बालिका विजयेन प्रसन्ना अस्ति। तस्याः हस्ते विजयचिह्नं ट्रॉफी इति अस्ति। स्फोरकपत्रे लिखितमस्ति पर्यायपदानि अमरकोशः वपुः, गात्रं वपुः, संहननं शरीरं वर्ष्मविग्रहः। नराः मनुष्याः, मानुषाः मर्त्याः, मनुजा मानवाः नराः। भूतिः विभूतिर्भूतिरैश्वर्यं, विभूतिः भूतिः ऐश्वर्यं। मनः चित्तं तु चेतो हृदयं, स्वान्तं हृन्मानसं मनः। बुद्धिः बुद्धिमनीषाधिषणाधिः, प्रज्ञाशेमुषी मतिः। प्रक्षेपो लब्धिश्चित्संवित्, प्रतिपद्यप्तिचेतनाः। धनं द्रव्यं वित्तं स्वपतेयं, रिक्तं मृक्तं धनं वसु। हिरण्यं द्रविणं द्युम्नं थैर्, अविभवा अपि। पंडितः विद्वान् विपश्चिद्दोषज्ञः, संसुधिः कोविदो बुधः। धीरो मनीषी ज्ञः प्राज्ञः, संख्यावान् पंडितः कविः। दिवाकरः सूर्य आदित्य द्वादशात्मदिवाकराः। भास्कराहस्करपद्मः, प्रभाकर विभाकराः। जन्तुः प्राणी तु चेतनो जन्मी, जन्तुजन्यो शरीरिणः। जातिर्जातं च सामान्यं, व्यक्तिस्तु पृथगात्मता। रिपुः रिपौ वैरी सपत्नारी, द्विषद्वेषण दुर्हृदः। पृष्ठसङ्ख्या 28 परियोजनाकार्यम्। एकं शुद्ध इति धातोः लट्लकारस्य रूपाणि स्फोरकपत्रे लिखित्वा आनयन्तु। 2 सुभाषितेषु आगतानि तृतीयाविभक्तिरूपाणि सङ्गृह्य उत्तरपुस्तिकायां लिखन्तु। तेषां प्रयोगं कृत्वा वाक्यानि अपि लिखन्तु। अत्र एकं चित्रमस्ति। चित्रे शिक्षकः अस्ति। सः हस्तेन श्यामपट्टे निर्दिशति। श्यामपट्टे सुभाषितम् इति विलिखितम् अस्ति। छात्राः श्यामपट्टं पश्यन्ति। कार्यकलापः सुभाषितकण्ठपाठविषये एकां प्रतियोगितां वर्गे, कक्षायां, विद्यालये च आयोजयन्तु। इति द्वितीयः पाठः समाप्तः।
सद्यः भवन्तः शृण्वन्तः सप्तमी कक्षायाः संस्कृतध्वनिपाठ्यपुस्तकं दीपकं ध्वन्याङ्कनं वीरेन्द्र रावत वाचनस्वरः डॉक्टर चंचल झा निर्माण सहयोगिनः कुसुमलता निर्देशनं निर्माणं च विमलेश चौधरी प्रस्तुतिः च CIET NCERT नवदेहली भारतम्।